भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानं सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। यस्संस्तुता सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैर्जगत्त्रितयचित्तहरैरुदारैः स्तोषै किलाहमपि तं प्रथमं जिनेन्द्रम्। बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहं बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्या क इच्छति जना सहसा ग्रहीतुम्। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रं को वा तरितुमलमम्बुनिधिं भुजाभ्याम्। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्तः प्रीत्यात्मवीर्यमविचार्य मृगी मृगेन्द्रं नाभ्येति किं निजशिशो परिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखुरी कुरुते बलान्मां यत्कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिका निकरैकहेतु। त्वत्संस्तवेन भवसन्ततिसन्निबद्धं पापं क्षणात् क्षयमुपैति शरीरभाजाम् आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशुभिन्नमिव शार्वरमन्धकारम्। मत्वेति नाथ तव संस्तवनं मयेद मारभ्यते तनुधियापि तव प्रभावा चेतो हरिष्यति सतां नलिनी दलेषु मुक्ता फलद्युतिमुपैति ननूदबिन्दु। आस्तां तव स्तवणमस्तसमस्तदोषं त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। नात्यद्भुतं भुवनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमभीष्टुवन्तः तुल्या भवन्ति भवतो ननु तेन किं वा भूत्या श्रितं य इह नात्मसमं करोति। दृष्ट्वा भवन्तमणिमेषविलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षुः पीत्वा पया शशिकर द्वितिदुग्धसिन्धो क्षारं जलं जलनिधे रसितुं क इच्छे। यैषान्तरागरुचिभिः परुमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूत तावन्त एव खलु तेऽप्यणवा पृथिव्या यत्ते समानमपरं न हि रूपमस्ति। वक्त्रं क्व ते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्व निशाकरस्य। यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रा गुणास्त्रिभुवनं तव लङ्घयन्ति। ये संसृता स्त्रिजगदीश्वरनाथमेकं कस्तान् निवारयति सञ्चरतो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गं कल्पान्तकालमरुता चलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित्। निर्धूमवर्तिरपवर्जिततैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि। गम्यो न जातु मरुतां चलिताचलानां दीपो परस्त्वमसि नाथ जगत्प्रकाशः। नास्तं कदाचिदुपयासि न राहुगम्य स्पष्टीकरोषि सहसा युगपज्जगन्ति। नाम्भो धरोदरनिरुद्धमहाप्रभाव सूर्यातिशायि महिमासि मुनीन्द्रलोके। नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानां बिभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वशशाङ्कबिम्बम्। किं शर्वरीषु शशिनाह्नि विवस्वता वा युष्मन् मुखेन्दुदलितेषु तमः सुनाथ। निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारनम्रै। ज्ञानं यथा त्वयि विभाति कृतावकाशः नैवं तथा हरिहरादिषु नायकेषु। तेजः स्फुरन्मनिषु याति यथा महत्त्वं नैवं तु काचशकले किरिणाकुलेऽपि। मन्ये वरं हरिहरा दय एव दृष्ट्वा दृष्टेषु एषु हृदयं त्वयि तोषमेति। किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि। स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्या सुतं तदुपमं जननी प्रसूता। सर्वा दिशो दधति भाणि सहस्ररश्मिं प्राचेव दिग्जनयति स्फुरदंशुजालम्। त्वामामणन्ति मुनया परमं पुमास मादित्यवर्णममलं तमसा पुरस्तात्। त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्या शिवा शिवपदस्य मुनीन्द्रपन्था। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माणमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रमदन्ति सन्तः। बुद्धस्त्वमेव विबुधार्चितबुद्धिबोधा त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात्। धातासि धीरशिवमार्गविधिर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि। तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ। तुभ्यं नमः क्षितितलामलभूषणाय। तुभ्यं नमस्त्रिजगता परमेश्वराय। तुभ्यं नमो जिनभवोदधिशोषणाय। को विस्मयोऽत्र यदि नाम गुणैरशेषे स्त्वं संसृतो निरवकाशतया मुनीश। दोषै रूपात् विविधाश्रयजातगर्वे स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि। उच्चैरशोकतरुसंसृतमुन्मयूख मा भाति रूपममलं भवतो नितान्तं। स्पष्टोल्लसत्किरणमस्ततमो वितानं बिम्बं रवेरिवपयो धरपार्श्ववर्ती। सिंहासने मणिमयूखशिखाविचित्रे विभ्राजते तव वपुः कणकावदातं। बिम्बं वियद्विलसदंशुलतावितानं तुङ्गो दयादृशिरसीव सहस्ररश्मे। कुन्दावदातचलचामरचारुशोभं विभ्राजते तव वपुः कलधौतकान्तं। उद्यच्छशाङ्कशुचिनिर्झरवारिधार मुच्चैस्तटं सुरगिरिरिवशातकौम्भम्। छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैः स्थितं स्थगितभानुकरप्रतापं। मुक्ता फलप्रकरजालविवृद्धशोभं प्रख्यापयत्रिजगता परमेश्वरत्वम्। गम्भीरताररवपूरितदिग्विभाग त्रैलोक्यलोकशुभसङ्गमभूतिदक्षः। सद्धर्मराजजयघोषणघोषकासन् खेदुन्दभिर्ध्वनितिते यशसप्रवादी। मन्दारसुन्दरनमेरुसुपारिजात सन्तानकादिकुसुमोत्करवृष्टिरुद्धा। गन्धोदबिन्दुशुभमन्दमरुत्प्रपाता दिव्यादिवपतिते वयसां ततिर्वा। शुम्भत्प्रभावलयभूरिविभाविभोस्ते लोकत्रये द्युतिमतां द्युतिमाक्षिपन्ति। प्रोद्यद्दिवाकरनिरन्तरभूरिसङ्ख्या दीप्त्या जयत्यपि निशामपि सोमसौम्याम्। स्वर्गापवर्गगममार्गविमार्गणेष्टः सद्धर्मतत्त्वकथनैकपटु स्त्रीलोक्यः। दिव्यध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभावपरिणामगुणैः प्रयोज्यः। उन्नीन्द्रहेमनवपङ्कजपुञ्जकान्ति पर्युल्लसन् नखमयूखशिखाभिरामो। पादो पदानि तव यत्र जिनेन्द्र दत्तः पद्मानि तत्र विबुधा परिकल्पयन्ति। इत्थं यथा तव विभूतिरभुज्जिनेन्द्र धर्मोपदेशनविधो न तथा परस्य। यादृक्प्रभादिनकृतः प्रहतान्धकारा तादृक्कृतो ग्रहगणस्य विकासिनोऽपि। श्चोतन्मदाविलविलोलकपोलमूल मत्त भ्रमद्भ्रमरणादविरुद्धकोपम्। ऐरावताभमिभमुद्धतमापतन्तं दृष्ट्वा भयं भवति नो भवदाश्रितानाम्। भिन्नेभ कुम्भगलदुज्ज्वलशोणिताक्त मुक्ता फलप्रकरभूषितभूमिभागः बद्धः क्रमक्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचलसंसृतं ते। कल्पान्तकालपवनोद्धतवह्निकल्पं दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गं विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नामकीर्तनजलं शमयत्यशेषम्। रक्ते क्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्फणमापतन्तम् आक्रामति क्रमयुगेन निरस्तशङ्कः त्वन्नामनागदमणि हृदि यस्य पुंसः। वल्गत्तुरङ्गगजगर्जितभीमनाद माजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात्तम इवाशुभिदामुपैति। कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारतरणा तुरयोध भीमे युद्धे जयं विजितदुर्जयजेयपक्षा स्त्वत्पादपङ्कजवनाश्रयिनो लभन्ते। अम्भोनिधोक्षुभितभीषणनक्रचक्र पाठीनपीठभयदोल्वणवाडवाग्नो उद्भूतभीषणजलोदरभारभुग्ना शोचां दशामुपगताश्च्युतजीविताशः त्वत्पादपङ्कजरजो मृतदिग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपाः। आपादकण्ठमुरुशृङ्खलवेष्टिताङ्ग गाढं बृहन् निगडकोटिनिगृष्टजङ्घा त्वन्नाममन्त्रमनिशं मनुजा स्मरन्तः सद्य स्वयं विगतबन्धभया भवन्ति। मत्तद्विपेन्द्रमृगराजदवानलाहि सङ्ग्रामवारिदमहोदरबन्धनोत्थं तस्याशु नाशमुपयाति भयं भियेव यस्तावकं स्तवमिमं मतिमानधीते। स्तोत्रस्रजं तव जिनेन्द्रगुणैर्निबद्धां भक्त्या मया विविधवर्णविचित्रपुष्पां धत्ते जनो य इह कण्ठगतामजस्रं तं मानतुङ्गमवशा समुपैति लक्ष्मीः तं मानतुङ्गमवशा समुपैति लक्ष्मीः।